श्री गणेशाय नमः। श्री गणेश कीलक स्तोत्रम। दक्ष उवाच। गणेश कीलकं ब्रह्मन् वद सर्वार्थदायकं मंत्रादीनां विशेषेण सिद्धितं पूर्णभावतः। मुद्गल उवाच। कीलकेन विहीनाथश्च मंत्रानेव सुखप्रदः। आदौ कीलकमेवं वे पठित्वा जपमाचरेत् तदा वीर्ययुता मन्त्रा नानासिद्धिप्रदायकः भवन्ति नात्र सन्देहः। कथयामि यथा श्रुतं समादिष्टं चङ्गिर्सा मह्यं गुह्यतमं परं सिद्धितं वे गणेशस्य कीलकं शृणुमानद। अस्य श्रीगणेशकीलकस्य शिवऋषिः अनुष्टुप् छन्दः श्रीगणपतिर्देवता। ॐ गं योगाय स्वाहा। ॐ गं बीजं विद्याशक्ति गणपतिप्रीत्यर्थे जपे विनियोगः। छन्दऋषयादिन्यासांश्च कुर्यादादौ तथा परान् एकाक्षरस्यैव दक्ष खड्गानाचरेत् सुधी। ततो ध्यायेत् गणेशानं ज्योतिरूपधरं परं मनोवाणीविहीनं च चतुर्भुजविराजितं। शुण्डादण्डमुखं पूर्णं द्रष्टुं नैव प्रशक्यते विद्यासमायुक्तं विभूतिभिरुपासितम्। एवं ध्यायत्वा गणेशानं मानसेह पूजयेत् पृथक् पञ्चोपचारकैर्दक्षः ततो जपं समाचरेत्। 21वारं तु जपं कुर्यात् प्रजापते। ततः स्तोत्रं समुच्चार्य पश्चात् सर्वं समाचरेत्। रूपं बलं श्रियं देहि यशो वीर्यं गजाननं मेधां प्रज्ञां तथा कीर्तिं विघ्नराज नमोऽस्तु ते। यदा देवादयः सर्वे कुण्ठिता दैत्यपेह कृताः तदा त्वं तानि हत्य स्म करोषि वीर्यसंयुतान्। तथा मन्त्रा गणेशान् कुण्ठिताश्च दुरात्मभिः शापैश्च तान् सवीर्यास्ते कुरुष्व त्वं नमो नमः। शक्तय कुण्ठिताः सर्वाः स्मरणेन त्वया प्रभो ज्ञानयुक्ताः सवीर्याश्च कृता विघ्नेस्ते नमः। चराचरं जगत्सर्वं सत्ताहीनं यदा भवेत् त्वया सत्तायुतं डुण्डे स्मरणेन कृतं च ते। तत्त्वानि वीर्यहीनानि यदा जातानि विघ्नप स्मृत्या ते वीर्ययुक्तानि पुनर्जातानि ते नमः। ब्रह्माणि योगहीनानि जातानि स्मरणेन ते यदा पुनर्गणेशान् योगयुक्तानि ते नमः। इत्यादि विविधं सर्वं स्मरणेन च ते प्रभो सत्तायुक्तं बभूवेव विघ्नेशाय नमो नमः। तथा मन्त्रा गणेशान् वीर्यहीना बभूविरे स्मरणेन पुनर्डुण्डे वीर्ययुक्तान् कुरुष्व ते। सर्वं सत्तसमायुक्तं मन्त्रपूजादिकं प्रभो मम नाम न भवतु ते वक्रतुण्डाय ते नमः। उत कीलय महामन्त्रान् जपेन् स्तोत्रपाठत सर्वसिद्धिप्रदा मन्त्रा
भवन्तु त्वत्प्रसादतः। गणेशाय नमस्तुभ्यं हैरम्बायकदन्तिने स्वानन्दवासिने तुभ्यं ब्रह्मणस्पतये नमः। गणेशकीलकमिदं कथितं ते प्रजापते शिवप्रोक्तं तु मन्त्राणाम् उत्कीलनकरं परम्। यः पठिष्यति भावेन जपत्पाते मन्त्रमुत्तमं स सर्वसिद्धिमाप्नोति नानामन्तरसमुद्भवाम्। ऐनं त्यक्त्वा गणेशस्य मन्त्रं जपति नित्यदा स सर्वफलहीनश्च जायते नात्र संशयः। सर्वसिद्धिकरं प्रोक्तं कीलकं परमाद्भुतं पुराणेन स्वयं शम्भुर्मन्त्रजं सिद्धिमालभत्। विष्णुर्ब्रह्मादयो देवा मुनयो योगिनः परे अनेन मन्त्रसिद्धिं ते लेभीरे च प्रजापते। ऐलः कीलकमाद्यं वै कृत्वा मन्त्रपरायण गतः स्वानन्दपुर्यां स भक्तराजो बभूवः। शस्त्रीको जडदेहेन ब्रह्माण्डमवलोक्य तु गणेशदर्शनेनैव ज्योतिरूपो बभूवः। दक्ष उवाच एलो जडशरीरस्थः कथं देवादिकैर्युतं ब्रह्माण्डं सददर्शेव तन्मे वद कुतूहलम्। पुण्यराशिः स्वयं साक्षान् नरकादीन् महामते अपश्यच्च कथं सोऽपि पापी दर्शनयोग्यकान्। मुद्गल उवाच विमानस्थः स्वयं राजा कृपया तान् ददर्शः गणेशानां जडस्थश्च शिवविष्णुमुखान् प्रभो स्वानन्दगे विमाने ये संस्थितास्ते शुभाशुभे योगरूपतया सर्वे दक्ष पश्यन्ति चाञ्जसा। एतत्ते कथितं सर्वम् एलस्य चरितं शुभं यः शृणोति स विमर्तयः भुक्तिं मुक्तिं लभेत् ध्रुवम्। इति श्रीमुद्गलमहापुराणे पञ्चमे खण्डे लम्बोदरचरिते श्रवणमाहात्म्यवर्णनं नाम पञ्चचत्वारिंशत्तमोऽध्याये श्रीगणेशकीलकस्तोत्रं सम्पूर्णम्।